श्री वेंकटेश स्तोत्रम संस्कृत। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मितविक्रमः संकर्षणो निरुक्तश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनरसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता मधुरः पुरुषोत्तमं चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचक भूतावासो गिरावासः श्रीनिवासः श्रियःपतिः अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णोर्रमति तेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते। राजद्वारे पठेद्घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्। रोगार्ते मुच्यते रोगात् बन्धो मुच्यत बन्धनात्। यदुद्दिष्टं ततं लोके तत्प्राप्नोत्य संशयः। ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनम् असर्वैश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम्। स्वामी पुष्करिणी तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। श्रीकृष्णार्पणमस्तु।